सर्वेभ्यः नमो नमः। प्रिय बालकाः, अद्य वयं लघुसिद्धान्तकौमुद्यान्तर्गतं कृदन्तप्रकरणे कृत्यप्रक्रियामधिकृत्य अग्रिमसूत्राणि पठामः। प्रिय बालकाः, अग्रिमं सूत्रं वर्तते कृत्य लुटो बहुलम्। कृत्य लुटो बहुलम्। अत्र कृत्य लुटः एकं पदं, बहुलम् इति द्वितीयं पदम्। कृत्याश्च लुट् च कृत्य लुटः इत्यत्र इतरेतर योगद्वन्द्वः अस्ति, बहुलम् इति पदम् अस्ति। कृत्याः लुट् च धातोः विहिता प्रत्ययाः बहुलम् स्युः इति सूत्रार्थः अस्ति। एतत् विधिसूत्रमस्ति। कृत्याः इत्युक्ते कृत्यसंज्ञक प्रत्ययः। ये सप्त प्रत्ययाः सन्ति, तव्यत् अनियर् इत्यादयः, ते सप्त प्रत्ययाः पुनः लुट् प्रत्ययः। एते सर्वेपि प्रत्ययाः बहुलं स्युः। बहून् अर्थान् लाति अर्थात् गृह्णाति आदत्ते वा इति बहुलम्। अर्थात् यत् बहून् अर्थान् प्रकटयति तत् बहुलं भवति। क्वचित् प्रवृत्ते क्वचिदप्रवृत्ते क्वचिद् विभाषा क्वचिदन्यदेव विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति। क्वचित् प्रवृत्ति अर्थात बाहुलकं कार्यं कुत्रचित् अयोग्य स्थानेषु अपि प्रवर्तते। क्वचित् अप्रवृत्ति इत्यस्य तात्पर्यमस्ति कुत्रचित् प्रवृत्ति योग्य स्थानेषु अपि न प्रवर्तते बाहुलकात्। अर्थात यत्र सूत्रस्य प्रवृत्ति भवितव्या तत्रापि कार्यं न भवति। पुनः अस्ति विधेय विधानं बहुधा समीक्ष्य। क्वचित् विभाषा, क्वचित् कुत्रचित् कार्यं भवति विभाषा अर्थात विकल्पेन। क्वचित् विकल्पेन कार्यं प्रवर्तते, क्वचित् अन्यदेव। अन्यदेव इत्यस्य तात्पर्यमस्ति बाहुलकात् कुत्रचित् अन्यदपि कार्यं भवितुम् अर्हति। यथा कृत्यलुटो बहुलम् इति सूत्रे कृत्याः लुट् प्रत्ययश्च बहुलम् इति कथिताः सन्ति। एतेन इमे प्रत्ययाः प्रातिपदिक नियमेभ्य विपरीत स्थानेषु अपि प्रवृत्ताः भविष्यन्ति। उदाहरणार्थं यथा कृत्य प्रत्ययाः भावकर्मणोः एव विधीयन्ते, परन्तु एते प्रत्ययाः कर्ण संप्रदानादि अन्य कारकेषु अपि दृश्यन्ते। स्नान्ति अनेन इति स्नानीयं चूर्णम्। अनेन स्नान्ति, अत्र कर्णे अस्ति अयं प्रत्ययः। कर्णे कृत् प्रत्ययः अनियर् संज्ञकः दृश्यते। दीयते अस्मै इति दानीयो विप्रः। अत्र संप्रदान कारकेऽपि कृत्य संज्ञक अनियर् प्रत्ययः भवति इति अस्ति क्वचित् बहुलम् इत्यस्य तात्पर्यम्। पुनः अग्रिमं सूत्रमस्ति। अत्र स्नान्ति अनेन इति स्नानीयं चूर्णम्। स्नानीयम् इत्यस्य प्रयोग सिद्धिं वयं कुर्मः। स्नानीयम् इत्यत्र स्नान्ति अनेन इत्यर्थे अकर्मकात् स्ना धातोः भावे प्राप्तं भवति पूर्वम् अनियर् प्रत्ययः। पुनः प्राप्तौ अपि कृत्य लुटो बहुलम् इति सूत्रेण बाहुलकात् करणे अनियर् प्रत्यये सौजस् इत्यादिना प्रथमैकवचने सुप्रत्यये स्वादिकार्ये सुस्थाने अमादेशे अमि पूर्व इति पूर्वरूपे कृते स्नानीयम् इति रूपं सिद्धं भवति। पुनः अस्ति दानीयः विप्रः। दीयते अस्मै इत्यर्थे दा धातु रुदाय दाने धातु अस्ति अत्र, तो दा शेषः भवति। दा धातुः कृत्य लुटौ बहुलम् इति बाहुलकात् संप्रदाने अर्थे अनियर् प्रत्यये दा अनीय दीर्घसन्धिकरणेन दानीय स्वादिकार्ये दानीयः इति रूपं सिद्धं भवति। पुनः सूत्रं वर्तते अचो यत्। अत्र अचः एकं पदं, यत् इति द्वितीयं पदम्।
विधिसूत्रमिदमस्ति अचः इत्यत्र पंचमी विभक्ति एकवचनं दृश्यते। यत् इति प्रथमान्तं पदमस्ति। अचः इत्युक्ते अजन्तात् धातोः। अजन्तात् इत्युक्ते अच अन्ते यस्य सः अजन्तः तस्मात् अजन्तात्। अत्र अजन्तात् इति शब्दे बहुव्रीहि समासः अस्ति। अच अन्ते यस्मात् सः अजन्तः तस्मात् अजन्तात्। अच इत्युक्ते अचस्वराः। अचस्वराः ए ई उ ऋ रि ए ओ ऐ औ इति अच प्रत्याहारस्य वर्णः यदि अन्ते अस्ति तादृशात् धातोः यत् प्रत्ययः स्यात्। उदाहरणं चेयम्। अजन्तात् धातोः यत् प्रत्ययः भवति। यत् प्रत्यये तकारः संज्ञके अस्ति, यकारः शीर्षे भवति। तो चेयम् अत्र चीय चयने धातु ची शेषे अस्ति। अत्र ची इत्यत्र इकारः अच अस्ति। अच प्रत्याहारान्तर्गतम् इकारः आगच्छति। तो चीय चीय चयने धातु सकर्मक धातु अस्ति। तो सकर्मक धातु कर्मणि अचोयत् इति सूत्रेण यत् प्रत्यय भवति। यत् प्रत्यय आर्धातुक संज्ञा सा आर्धातुकं शेषः इति आर्धातुक संज्ञा भविष्यति। आर्धधातुक संज्ञायाः फलमस्ति सार्वधातु कार्धधातु कयोः। अर्थात सार्वधातु प्रत्यय परे अथवा आर्धधातु प्रत्यय परे इकारस्य एकारः गुणः भवति इति सूत्रेण इगन्ताङ्गस्य गुणः भवति। ची इगन्त अंगम अस्ति। इकारस्य स्थाने इकारः भविष्यति। चे य स्वादिकार्यकरणेन कृतधि समासस्येति प्रातिपदिक संज्ञा सौजस् इति सु आगच्छति। अतोऽम् द्वारा सुस्थाने अमि पूर्व इति भूत्वा चेयम् इति रूपं सिद्धं भविष्यति। अग्रे सूत्रम् अस्ति ईद्यति। ईद्यति इत्यत्र स्पष्टरूपेण पदद्वयं दृश्यते। एकं पदम् ईद्, द्वितीयं पदं यति। ईद् इति प्रकरणम् अत्र अस्ति, अतः दीर्घिकारः एव भवति। यति इत्यत्र सप्तमी एकवचनं पदमस्ति। यत् शब्दस्य सप्तमी एकवचने यति इति रूपं भवति। यति इत्यस्य अर्थः भवति यति परे आतः ईत् स्यात्। आतः ईत् स्यात् इत्यस्य तात्पर्यमस्ति आकारस्य स्थाने ईकारः भवति यति परे। यत् प्रत्यय परे भवति तदा आकारस्य स्थाने ईकारादेशः भवति यति। उदाहरणम् एतस्य अस्ति देयं ग्लेयम्। प्रिय छात्राः, देयं ग्लेयम् अनयोः सिद्धिं कुर्मः। देयम् इत्यत्र डुदाय दाने इति धातु अस्ति। इत्यस्मात् धातोः सर्वप्रथमम् अचोयत् इति सूत्रेण यत् प्रत्ययः क्रियते अस्य अनुबन्धनोपकरणेन दा य इति शेषः भवति। ईद्यति इति आकारस्य स्थाने ईकारः क्रियते दी य इति भवति। आर्धधातुक संज्ञकत्वात् सार्वधातुकार्धातुकयोः इति सूत्रेण ईकारस्य स्थाने एकारः गुणः भवति। दे य इति भवति। स्वादिकार्यकरणेन देयम् इति रूपं सिद्धं भवति। ग्लेयम् ग्लै हर्षक्षये इति धातोः आदैच उपदेशे स्थिति इति सूत्रेण ऐकारस्य स्थाने आत्वं भवति। तो ग्लै इति ऐकारस्य आकारः ग्ला इत्यवस्थायां पूर्वं यत् प्रत्ययः भविष्यति एतेन सूत्रेण अचोयत्। ग्ला य पुनः आकारान्तत्वात् यत् प्रत्यय परे अस्ति, अतः ईद्यति इति सूत्रेण आकारस्य स्थाने ईकारः क्रियते। ग्लीय आर्धधातुक संज्ञा कारणात् सार्वधातुक आर्धधातुकयोः इत्यनेन ईकारस्य स्थाने एकारः गुणः भवति। ग्लेय स्वादिकार्यकरणेन ग्लेयम् इति रूपं सिद्धं भवति। पुनः सूत्रं वर्तते पोरदुपधात्। एतदपि विधिसूत्रमस्ति। इत्यस्मिन् सूत्रे पोः अत् उपधात्। पोः अत् उपधात्। पोः इति पूशब्दस्य पंचमी षष्ठी मध्ये भवति। अत्र पंचमी एकवचनमस्ति पोः।
इत्युक्ते पवर्गान्तात्। यदि सूत्रे संधि कार्यं पश्यामः तो पोः अत् ओरत् ऋत्वसन्धि, अत् उपधात् अदुपधात् जस्त्वमस्ति, पैवर्गान्तात् अदुपधात् यत् स्यात्। पवर्गान्त धातोः अकार यदि उपधायाम् अस्ति तादृशात् पवर्गान्तात् धातोः यत् प्रत्यय भवति। एषः यत् प्रत्ययः ण्यतोपवादः, ण्यत् प्रत्ययस्य अपवादभूतः अस्ति। प्रिय छात्राः, शप लभ इति धातुद्वयं पैवर्गान्तम्। शप इत्यत्रापि पकारे अन्ते अस्ति, लभ इत्यत्र भकारः, एतद्वयमपि पवर्गान्तम् अस्ति। पवर्गान्त पुनः उभयत्रापि अकारः उपधायामपि अस्ति। शप इति पकारात् पूर्वम् अकारः अस्ति, अलौन्त्यात् पूर्वोपधा इति कथनेन अकारोपद धातुः अस्ति। शप लभ द्वयमपि अस्मात् कारणात् पौर्दुग्धात् इति सूत्रेण अत्र यत् प्रत्ययः क्रियते। उदाहरणानां सिद्धिं कुर्मः। नीचे पश्यन्तु। शप्यं शप आक्रोशे अर्थे धातु अस्ति शप धातु। शपि आक्रोशे इत्यर्थे धातोः पौर्दुग्धात् इति यत् प्रत्यये अनुबन्धलोपे य शेषः भवति। शप य स्वादिकार्यकरणेन शप्यम् इति रूपं सिद्धं भवति। एवमेव लभ्यम् एतदपि सेत्स्यति। अत्र लभ्यम् इत्यत्र डूलभश् धातु अस्ति प्राप्ति अर्थे। डूलभश् प्राप्तौ इत्यस्मात् धातोः पौर्दुग्धात् इति यत् प्रत्यये अनुबन्धलोपे स्वादिकार्ये अत्रापि पूर्ववत् शप्यं वत् लभ्यम् इति रूपं सिद्धं भवति। अग्रे सूत्रं वर्तते एतिस्तु शास् व्रीद्रीजुषः क्यप्। एतिस्तु शास् व्रीद्रीजुषः क्यप्। प्रिय विद्यार्थिनः, अत्र पदद्वयमस्ति। प्रथमं पदम् एतिस्तु शास् व्रीद्रीजुषः, द्वितीयं पदं क्यप् इति अस्ति। एतत् सूत्रं विधिसूत्रम् अस्ति। एभ्यः क्यप् स्यात्। एभ्यः इत्युक्ते एतिस्तु शास् व्रीद्रीजुषः, जुष जुषभ्यः। एते षड् धातवः सन्ति। अत्र एति इण् धातुः रूपम् अस्ति अत्र। तो एति इत्युक्ते इण्, एतिश्च स्तुश्च साश्च व्रीश्च द्रीश्च जुश्च। एभ्यः सर्वेभ्यः अपि एतिस्तु शास् व्रीद्रीजुषभ्यः इति पदम् अत्र इतरेतर द्वन्द्वसमासयुक्तं भवति। प्रिय विद्यार्थिनः, एतेन सूत्रेण क्यप् विधानं क्रियते। एति इत्यस्य उदाहरणमस्ति इत्यः। भवन्तः क्रमशः एतस्याम् उदाहरणानां सिद्धिम् अग्रे द्रक्ष्यन्ति। एतेन सूत्रेण क्यप् प्रत्ययः भवति। क्यप् प्रत्यये यकारः शेषः भवति। यकार अत्र लशक् व तद्धिते इति सूत्रेण ककारस्य इत्संज्ञा भवति। पकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा क्रियते। एतेन सूत्रेण क्यप् विधानं क्रियते। तदा एव इत्यस्तुत्यः शिष्यः वृत्त्यः तृतीय आदित्यः जुष्यः एतानि सर्वाणि अपि उदाहरणानि सिद्धानि भवन्ति। रस्वस्य पिति कृति तुक्। रस्वस्य अत्र एकं पदं, पिति द्वितीयं, कृति तृतीयं, तुक् इति तृतीयं पदम्। प्रिय बालकाः, एतस्मिन् सूत्रे 4 पदानि सन्ति। एतत् सूत्रम् अष्टाध्यायी ग्रन्थस्य षष्ठ अध्यायस्य प्रथम पादस्य 170तमं सूत्रं वर्तते। एतत् सूत्रं विधिसूत्रम् अस्ति। इत्यः स्तुत्यः तुकागमं करोति। कदा? पित् कृत् परे पकार इत्संज्ञक कृत् प्रत्यय यदि परे भवति तर्हि ह्रस्वस्य तुगागमः एतेन सूत्रेण क्रियते। उदाहरणद्वयमस्ति अत्र। इत्यः स्तुत्यः। एतुं योग्यः इत्यर्थे इणगतौ धातोः एतिस्तु शास् व्रीद्रीजुषः क्यप् इति क्यप् प्रत्यये अनुबन्धलोपे क्यप् इत्यत्र यकारः शेषः भवति। इदानीं य पकार इत्संज्ञक कृत् संज्ञक प्रत्ययः अस्ति। तो किन्ति च
इति द्वारा गुण निषेध कित्वात् गुणाभाव गुण निषेध भविष्यति। अत्र एतत्र सार्वधातुकार्धातुकयोः द्वारा एका इणित्यस्य गुणाभावः भविष्यति, एकारस्य प्राप्तिः अस्ति। यतोहि आर्धातुक संज्ञकः क्या प्रत्यय अस्ति, अतः सार्वधातुकार्धातुकयोः इत्यनेन गुण प्राप्ति अस्ति, परंतु कित्वात् किंतिचे द्वारा निषेधः भविष्यति। इ तुकागमस्य तक्तय अस्ति एव इ त य इत्य स्वाधिकार्यकरणेन इत्यः इति रूपं सिद्धं भवति। अत्र क्य प्रत्यय पश्चात् तुकागमः भविष्यति। एवमेव स्तुत्यः इत्यत्रापि स्तूय स्तुतौ इति धातोः धात्वादे सहसा इति सस्य सत्वे सकारस्य सत्व पश्चात् निमित्तापाये नैमित्तिकस्याप्यपायः एतेन नियमेन टकारः तकाररूपेण परिवर्तितः भवति। स्तु इत्यस्मात् एतिस्तु शास् दृदृजुषः क्यप् इत्यनेन क्यप् प्रत्ययः भविष्यति। क्यपः अनुबन्धलोपे ह्रस्वस्य पिति कृति तुक् इति तुगागमः, अनुबन्धलोपे स्तुत्यः स्वाधिकार्यकरणेन सिद्धं भवति। पुनः अग्रे सूत्रमस्ति शासः इदं हलोः। शासः इदं हलोः, शासः अत्र एकं पदमस्ति, इदं हलोः इति द्वितीयं पदमस्ति। इदं हलो ईत् अंग हलो, अंग च हल च तयोः अंग हलो इति समासः अत्र क्रियते। विधिसूत्रम् इदमस्ति शासः उपधायाः इत् स्यात् अंगी हलादौ किंति। शास धातोः उपधायाः इकारः भवति अंग परे, हलादि कितिंगित अंग परे। शिष्यः, वृत्त्यः, आतृत्यः, जुष्यः। शिष्यः इत्यस्य सिद्धिं कुर्मः। शासु अनुशिष्टौ धातोः शासितुं योग्यः इत्यर्थे शासु अनुशिष्टौ इति धातोः एतिस्तु शास वृद्धिजुषः क्यप् इति क्यप् प्रत्यये शास य इति जाते। शासः इदं हलो इति शास धातोः उपधाभूतस्य आकारस्य इत्वे, एतेन सूत्रेण आकारस्य इत्वं भवति, तो सिसि य भवति। इत्यवस्थायां शासि वसि घसीनां च इत्यनेन दन्त्यसकारस्य मूर्धन्यादेशे शिष्य स्वादिकार्यकरणेन शिष्यः इति भवति। वृत्त्यः व्रीयवर्णे धातोः कर्मणि एतिस्तु शास वृद्धिजुषः क्यप् इति क्यप् प्रत्यये अनुबन्धलोपे व्रीय इति जाते। कित्वात् अत्र गुणाभावः भविष्यति। वृत्त्य स्वादिकार्यक तुगागमः ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तुगागमे अनुबन्धलोपे व्रीत य इति जाते स्वादिकार्यकरणेन वृत्त्यः एतत् रूपं सिद्धं भवति। एवमेव आदृत्य आंग इति उपसर्गपूर्वकात् दृङ् आदरे इति धातौ कर्मणि एतिस्तु शास वृद्धिजुषः क्यप् इति सूत्रेण क्यप् प्रत्यये कित्वात् गुणाभावे ह्रस्वस्य पिति कृति तुक् इति तुगागमे अनुबन्धलोपे स्वाधिकार्यकरणेन आदृत्यः इति रूपं सिद्धं भवति। जुष्यः जुसि प्रीति सेवनयोः धातोः कर्मणि क्यप् प्रत्ययकरणेन अनुबन्धलोपे ह्रस्वस्य पुगन्त लघुपदस्य च इति उपधाभूतस्य गुणः प्राप्तः भवति, किन्तु कित्वात् प्रत्ययस्य कित्वात् किंति च इति गुणनिषेधः स्वाधिकार्यकरणेन जुष्यः इति रूपं सिद्धं भवति।